वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारंभ करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। ओम श्री गुरुभ्यो नमः। हरि ओम। धन्यवादः महोदय। नमस्ते प्रशांत महोदय। नमस्ते महोदय। So we'll do little abhyasa. अत्र सूत्राणि सन्ति। So पदं दृष्ट्वा वक्तव्यं सकण्डं पदं वा अकण्डं पदं वा, निमित्तवर्णः कः, सूत्रं किं सूत्रं, केन सूत्रेण भवति, नित्यं भवति वा नत्वं, नो चेत् विकल्पेन वा न भवति वा इत्यपि वक्तव्यम्। विभूति महोदय, भवान् आरम्भं करोति वा? हरीणाम् निमित्तपद रेप् अस्ति। अतः णत्वं भवति। अस्तु, पदं किं पदं, सकण्डं पदं वा अकण्डं पदं वा? सकण्डं पदम्। सकण्डं पदम् इत्युक्ते किम्? सकण्डं समस्तपदं, नो चेत् संयुक्तपदम्। हरिणां एकमेव पदं, समस्तपदं नास्ति, एकमेव पदम्। एकमेव पदं, अतः अकण्डं किल? ओके। केन सूत्रेण भवति नत्वं? नित्यं। नित्यं भवति, सम्यक्। केन सूत्रेण? सूत्राणि सन्ति किल? केन सूत्रेण भवति? रेप् अस्ति। रेपः अस्ति, नकारः अस्ति, मध्ये किमपि अन्यः वर्णः अपि अस्ति वा? मध्ये ईकारवर्ण ईकारः अस्ति। अतः अत्र अव्यवधायकवर्णः अस्ति। अव्यवधायकवर्णः अस्ति। अव्यवधायकवर्णः अस्ति इत्युक्ते तत्र किं सूत्रमपि भवति? अत्र
स्लैड् दृष्ट्वा वदतु प्रथमसूत्रेण वा नो चेत् द्वितीय पेटिकायां सूत्रद्वयमस्ति सो द्वितीय प्रथम विषयेण वा रसाभ्यां नौणः समानपदे रसाभ्यां समानपदे अट्कुप् वाङ्मनं व्यवयेति नास्ति वा तत्र तस्य सूत्रस्य प्रसक्तिः तत्र नास्ति वा हरिणाम् अट्कुप् वाङ्मनं व्यवयेति अपि भवति अव्यवधायकवर्णः अस्ति चेत् तत्र अट्कुप् वाङ्मनं व्यवयेति इति सूत्रस्य प्रसक्तिः अपि अस्ति अस्तु रेफात् अनन्तरम् एव नत्वं भवति चेत् मध्ये किमपि अन्ये वर्णाः नास्ति चेत् केवलम् एकमेव सूत्रं भवति तत्र रसाभ्यां नोनः समानपदे किन्तु यदा मध्ये अन्ये वर्णाः अपि भवन्ति निमित्तवर्णः नकारः दन्तव्यनकारः तयोः मध्ये किमपि अन्ये वर्णाः अपि भवन्ति चेत् तत्र सूत्रद्वयस्य आवश्यकम् अस्ति रसाभ्यां नोन समानपदे अपि भवति तदनन्तरम् अट्कुप् वाङ्मनं व्यवयेति अपि भवति अस्तु सम्यक् अतः द्वितीयपेटिकायां सूत्रद्वयमस्ति तेन कारणेन एव णत्वं भवति नित्यम् धन्यवादः प्रशान्त् महोदय भवान् वदति वा महोदय विशेषणं this अखण्डं निमित्तवर्णः this is then निमित्तवर्ण श then सूत्रम विशेषणम सूत्रम then this there is nothing in between then rashabhyam and नित्यं अत्र शकारः अस्ति नकारः अस्ति मध्ये वर्णः अस्ति किल नास्ति किमर्थं नास्ति अकारः अस्ति अकारः अस्ति अतः सूत्रद्वयस्य प्रासक्तिः रसाभ्यां नोणः अट् कुप् वाङ्मनं व्यवयेति नित्यं भवति वा विकल्पेन भवति वा वैकल्पिकः वा This I'm not sure. नित्यमेव भवति नित्यम् अत्र यदा रसाभ्यां नोन समानपदे इति सूत्रस्य प्रयोगः अपि अस्ति यदा अट्कुप् वाङ् व्यवयेति इत्यस्य सूत्रस्य प्रयोगः अपि अस्ति चेत् तत्र नित्यमेव भवति विकल्पेन न विभूति महोदय परिभवेण अत्र रेप् अस्ति निमित्तवर्णं मध्ये ईकार अस्ति भ अस्ति व अस्ति एकार अस्ति अव्यवधायक वर्णानि सन्ति
अखंडम निमित्तवर्णम रेप सूत्रम किमर्थम् अखण्डम्? तत्र परि इति उपसर्गः अस्ति, भवेण इत्यपि अस्ति विभक्तिरूपं, पदद्वयम् अस्ति तत्र, अतः अतः सकण्डम्। सकंडम समस्तपदं। समस्तपदम् हम्म। सूत्र अच्छा पूर्वपद परि उत्तरपद भवेण। सम्यक्। पूर्वपदं संज्ञामगः प्रति। अत्र विभक्तिरूपम् अस्ति वा नास्ति वा? विभक्तिरूप अस्ति। का विभक्ति? अच्छा तृतीया विभक्ति प्रथम तृतीया विभक्ति एकवचने अस्ति। एकवचन। अत्र विभक्ति इति पदम् एतेषु केषु सूत्रेषु अस्ति? प्रातिपदिकान्त विभक्तिषु च। धन्यवादः। अतः अन्ते पश्यतु, तत्र आदौ पश्यतु एकमेव पदम् अस्ति वा नो चेत् पदद्वयम् अस्ति वा इति। पदद्वयम् अस्ति, विभक्तिरूपमपि अस्ति चेत् तत्र प्रातिपदिकान्त नुम् विभक्तिषु च इति सूत्रेण एव भवति। तत्र नित्यं भवति वा नो चेत् वैकल्पिकः वा? नित्यं भवति न, वैकल्पिकः। विकल्पेन एव भवति, अतः रूपद्वयम् अस्ति। परिभवेण इत्यपि सम्यक् एव, परिभवेन अपि सम्यक् एव। ओके। धन्यवादः। ऋणम् अखंडम and then anam. Then this is murdha. Adhikam na. This is then rashabhyam. No nah, no. Then. सम्यक्। केन सूत्रेण? सूत्रं रसाभ्यां नोनस्। सम्यक्। नोणः समानपदे. This is the first one. नित्यं वा वैकल्पिकः वा? नित्यं। नित्यं। सम्यक्। अस्तु। विभूति महोदय। उत्तरायणम् अखण्डम्। सम्यक्। निमित्तवर्ण रेप अस्ति, तत्परम् आकार अस्ति, य अस्ति, अव्यवधायक वर्णम्। अत्र उत्तरायणम् अखण्डम् इति उक्तवान् किल भवान्? अत्र रामायणं चिन्तयतु। रामायणम् इति अस्ति चेत्
अत्र एकमेव पदं वा नो चेत् पदद्वयमस्ति वा? अच्छा रामायणं राम अयणम् उत्तर तादृशं उत्तर अयणम् अतः पदं किं पदं? सकण्डं वा अखण्डं वा? सकण्डम् सकण्डं सम्यक्। पूर्वपदे उत्तर रेप् अस्ति निमित्तपदं निमित्तवर्णम् उत्तरपदे उत्तरपदे अयणम् सो अव्यवधायक वर्णानि सन्ति किन्तु इदानीं चिन्तयतु यदा तत्र पदं सकण्डम् इति भवति these two rules will be applied but apart from that the main rule you have to say so अत्र एतत् सम्यक् तृतीयसोपानं तत्र वदतु केन सूत्रेण भवति इति अयणम् रामायणम् इति अस्ति चेत् केन सूत्रेण भवति? रामायणं संज्ञा किल रामायणम् इस् ए नेम् पुस्तकस्य नाम उत्तरायणमपि नाम एव संज्ञा एव इदानीं सूत्रं दृष्ट्वा वदतु पदान्तस्य न तस्मात् पूर्वं पूर्वपदात् उत्तर पूर्वपदात् संज्ञामगः एतेन सूत्रेण संज्ञा इति अस्ति किल तत्र संज्ञा इत्युक्ते नाम उत्तरायणम् इत्यपि नाम अतः पूर्वपदात् संज्ञामगः इति सूत्रेण तत्र नत्वं भवति नित्यं भवति वा नो चेत् वैकल्पिकः वा निमित्तं नित्यं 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 सम्यक् रुकु महोदय भवती वदति वा धन्यवादः महोदय धन्यवादः आं महोदय नमस्ते नमस्ते मुष्णाति इट्स् अखण्डपदं निमित्तवर्ण इस् शकारः the sutra रसाभ्यां नोणः समानपदे सूत्राधारेण नत्वं नित्यं भवति सम्यक् धन्यवादः धन्यवादः महोदय दौर्भाग्येण दौर्भाग्येण
Sakhandam, no? Bhagyena. Bhagya adhikam daur. Daur. दौर् इति Sakhandam. एकं पदं सकण्डं Daur. And then Bhagyena. Then this is Daur. It is not Pratipadikam, no? Daur is no Pratipadikam. As far as I remember. Then it would be then. प्रातिपदिकस्य विषये इदानीं चिन्ता मास्तु अत्र रूपं किं रूपं विभक्तिरूपम् अस्ति किल तत्र तृतीया एकवचन Daur, then Ra, Refa Desha, then Murdha is Ra, then Rashabhyam, then Rashabhyam, then Daur Bha. Here, let me take your milk with me. No, did you grab the muffins? Rashabhyam. Hi, honey, we love you. Hi, daddy, we love you. Be safe. You got the skis. Okay. Bye. रुक्मिणी महोदय भवती कृपया म्यूट् करोति वा धन्यवादः So Daur like Ra, Refa Desha atra asti. Then joining to Bha. यदा तत्र विभक्तिरूपं दृश्यते झटिति अत्र प्रातिपदिकान्त नुं विभक्तिषु च इति सूत्रस्य अवकाशः अस्ति किन्तु तत्र नियमः अस्ति किल अत्र उत्तरपदे किमपि कवर्गीयवर्णः अस्ति चेत् केन सूत्रेण भवति Is it then Pratipadikanta? Kantanum Vibhaktishu. When you say Tritiya or Sasti Vibhakti in the end, you don't have to worry about the Pratipadikam. Okay. Yeah, Pratipadikantanum Vibhaktishu cha, that sutram will get applied here because of the Vibhakti. Vibhaktishu cha iti asti tasmin sutre. Kintu tatra Gakarah api asti. That is a special rule. Kumati cha. Kumati cha. अत्र कु इति अस्ति कु इत्युक्ते किं कावर्गीयवर्णाः कावर्गीयवर्णाः किमपि एकः वर्णः अपि उत्तरपदे अस्ति चेत् तत्र कुमति च इति सूत्रेण नत्वं वैकल्पिकः वा नित्यं वा वैकल्पिक कुमति च नित्यं नित्यं भवति अत्र पश्यतु परिभवेण इति अस्ति तत्र प्रातिपदिकान्तनुं विभक्तिषु च इति सूत्रस्य प्रयोगः एव भवति कुमति च इति सूत्रस्य प्रसक्तिः तत्र नास्ति किमर्थं तत्र उत्तरपदे किमपि कवर्गीयवर्णः नास्ति अतः प्रातिपदिकान्तनुं विभक्तिषु च इति सूत्रेण वैकल्पिकः तत्र रूपद्वयम् अस्ति किन्तु यदा किमपि कवर्गीयवर्णः दृश्यते चेत् उत्तरपदे कुमति च इति सूत्रेण णत्वं नित्यं भवति so that is the difference between these two sutras in pratipadikantanu vibhaktishu cha णत्वं विकल्पेन भवति but kumati cha iti sutrena णत्वं नित्यं भवति अतः एकमेव रूपं दौर्भाग्येण इति एकमेव रूपं किन्तु परिभवेण तत्र रूपद्वयं भवति परिभवेण इति अपि भवति परिभवेन द्वयमपि साधुरूपम्
अवगच्छति वा? Like this in the paribhavena, like it is always in the tritiya and the shashti vibhakti, and but if it's pratipadikam, then it is like vaikalpikaha asti, and in kumati it is always like nityam bhavati. नित्यं भवति. So when we do for daurbhagyena, the first rule you will go for is pratipadikanta num vibhakti shucha. But again atra uttarapade ka vargiya varnah asti iti karanena it doesn't become vaikalpikah, kintu kumati cha iti sutrena nityam bhavati. अस्तु, तो अत्र एव स्थगयामः. इतोपि स्लैड्स् अस्ति, अहं गृहपाठरूपेण एव कुर्वन्तु, समयः नास्ति. I created 4 slides but समयः नास्ति. अस्तु, छन्दः विषये पठिष्यामः. तस्मै, who is तस्मै? Bhagini, it's Chaitra. Oh, अस्तु. छन्दः एकनिमिषम्. कोऽपि पठति वा? छन्दः रुक्मिणी, ओ अस्तु महोदय, पठतु. शिक्षा कल्पो व्याकरणं निरुक्तं छन्दसां च यः ज्योतिषामयनं शास्त्रं वेदाङ्गानि षडेवतु. वेदस्य षडङ्गानि शिक्षा फोनेटिक्स नोज, कल्पः रिचुअल्स आर्म्स, व्याकरणं ग्रामर माउथ, निरुक्तं एटिमोलॉजी इयर्स, छन्दः प्रोसोडी फीट, ज्योतिषम एस्ट्रोनॉमी आइज. संस्कृते सा आदौ धन्यवादः महोदय. अत्र एतस्मिन् श्लोके वेदस्य अङ्गानि विषये अस्ति. शिक्षा, कल्पः, व्याकरणं, निरुक्तं, छन्दः, ज्योतिषं. वेदस्य 6 अङ्गानि. अत्र वेदपुरुषस्य नासिका, शिक्षा, भुजः, कल्पः, वेदपुरुषस्य मुखं व्याकरणं, तस्य कर्णः निरुक्तं, तस्य पादः छन्दः, तस्य नेत्रं ज्योतिषम् इति उच्यन्ते. अत्र छन्दः विषये वयं पठिष्यामः. छन्दः 3 फीट् इति अस्ति, पादः. यथा वयं पादाभ्यां वयम् अग्रे गन्तुं शक्नुमः. कुत्रापि वयं गन्तुम् इच्छति चेत् तत्र गन्तुं पादाभ्याम् एव वयं गन्तुं शक्नुमः. तादृशं वेदे अन्यानि अङ्गानि अपि सन्ति, शिक्षा, कल्पः, व्याकरणम् इति. तानि अङ्गानि छन्देः सहायेन वयं पठितुं शक्नुमः, ज्ञातुं शक्नुमः. यथा पादाभ्यां वयम् अग्रे गन्तुं शक्नुमः, तथा छन्देः वयम् अन्यानि अङ्गानि पठितुं शक्नुमः. तादृशम् अस्माकं ज्ञानविषये वयम् अग्रे गन्तुं शक्नुमः. अतः एव छन्दः पादः इति उच्यन्ते, वेदपुरुषस्य पादः. तस्य विना वयम् अन्यानि अङ्गानि न ज्ञातुं शक्नुमः, न पठितुं शक्नुमः.
रुक्मिणी महोदय भवती पठति वा? महोदय संस्कृते साहित्यरचनाः प्रायशः पद्यरूपेण भवन्ति इत्यतः छन्दः शास्त्रस्य अधिकं प्राधान्यम् अस्ति। छन्दः वेदः पद्यम् इच्छा। छन्दः पादौ तु वेदस्य पाणिनिः छन्दः पादौ तु वेदस्य छन्दोबद्धपदं पद्यम् छन्दयति आह्लादयति इति छन्दः अक्षराणां विन्यासरीतिः एव छन्दः। छन्दसः छन्दस् शब्दः सकारान्त नपुंसकलिङ्गः मनश्शब्दवत् प्रथमा विभक्तिः छन्दः छन्दसि छन्दांसि। धन्यवादः महोदय। धन्यवादः महोदय। अत्र साहित्यरचना, साहित्यम् इत्युक्ते लिटरेचर्। अत्र संस्कृते साहित्यरचनाः प्रायशः पद्यरूपेण भवन्ति। अतः मोस्ट ऑफ द संस्कृत लिटरेचर्स आर इन द फॉर्म ऑफ पद्यम्। छन्दः शास्त्रस्य अधिकं प्राधान्यम् अस्ति। सो अत्र छन्दंसि तत्र सर्वमपि छन्दसि सर्वमपि पद्यरूपेण भवति। पद्यम् इत्युक्ते किं वयम् अनन्तरं ज्ञास्यामः, किन्तु जानन्तु अत्र छन्दः इत्युक्ते पद्यरूपेण भवति इति। अत्र छन्दः इत्युक्ते वेदः इत्यपि अर्थः अस्ति। पाणिनिः अत्र अष्टाध्याय्यां वेदस्य अर्थे एव छन्दस्य उपयोगः करोति। अतः छन्दः इत्युक्ते वेदः इत्यपि एकः अर्थः अस्ति। पद्यं छन्दशास्त्रे छन्दः इत्युक्ते पद्यम् इति अर्थः। इच्छा इत्युक्ते कवेः इच्छा। कविः किं वक्तुम् इच्छति सः छन्दरूपेण वदति, काव्येषु छन्दरूपेण वदति। छन्दः पादौ तु वेदस्य इति पाणिनिः वदति। पाणिनिः छन्दः पादौ तु वेदस्य। छन्दोबद्धपदं पद्यं। यत् पदं छन्दोबद्धं भवति तत् पदं छन्दः इति, पद्यम् इति अर्थः। छन्दयति इत्युक्ते आह्लादयति इत्यपि एकः अर्थः अस्ति। आह्लादयति इत्युक्ते आनन्दं ददाति इति अर्थः। अतः एव हिरण्यकशिपु तस्य पुत्रस्य नाम प्रह्लादः। यः आनन्दं ददाति सः प्रह्लादः। तादृशम् आह्लादयति इत्युक्ते आनन्दं ददाति। अक्षराणां विन्यासरीतिः एव छन्दः। अक्षराणां क्रमः भवति। विन्यासः इत्युक्ते अरेंजमेंट और सॉर्टिंग ऑफ द अक्षरास्। रीतिः इत्युक्ते मैनर्। अतः अक्षराणां विन्यासरीतिः इत्युक्ते द अरेंजमेंट ऑफ लेटर्स इन अ सर्टेन मैनर, इन अ सर्टेन पैटर्न इति अर्थः। ये सर्वे अपि छन्देः परिभाषाः, डेफिनिशन्स्, वेरियस् डेफिनिशन्स्। किमपि संशयः अस्ति वा? न महोदय। Not very clear to me, at least. Chandayati like this, but like in the first part. Yeah. We will yeah, you will understand once we go ahead. Don't worry. No, the first part, like Vedasya Shada Angani, like there are 6 parts of the Chanda. These are the 6 parts, or Vedasya, like Ved ke. Vedas 6 parts are there.
and one of the part is chanda. So Veda Purushasya Angani iti bhavati. So we assume there is somebody called Veda Purusha and tasya padaha eva chandaha. Chanda, okay. Chanda padahu tu vedasya, like, okay, it's the same thing, yeah? So Vede anyaha vishayaha api santi. शिक्षा अस्ति, कल्पः अस्ति, व्याकरणम् अस्ति, निरुक्तम् अस्ति, ज्योतिषम् अस्ति. ये सर्वे वयं ज्ञातुं शक्नुमः. किन्तु यदा छन्दज्ञानम् अस्ति, छन्देः ज्ञानम् अस्ति, तस्मिन् समये सरलतया वयं ज्ञातुं शक्नुमः, पठितुं शक्नुमः, स्मर्तुं शक्नुमः. अतः छन्दशास्त्रं मुख्यः भवति, प्राधान्यं भवति. If you know Chanda Shastra, you can learn rest of the Vedas easily. Yes. Okay. This one, like you said, Aksharanam Vinyasa Ritihi. Vinyasa, you said is arrangement, you said? Sorting. Or sorting. Yeah, arrangement or sorting. Let's take it as arrangement itself. So arrangement of letters in a certain manner. That is Chandaha. And Vinyasa Ritihi, what is the meaning? Yeah, Vinyasaha ityukte arrangement. Ritihi ityukte manner. In a certain manner, the arrangement of letters. Okay. Vinyasa Riti. Agre sarema va? Amodya. So Chandaha pradhanyataya tatra संस्कृते काव्येषु दृश्यते, वेदेषु अपि दृश्यते. अत्र छन्दपरम्परा इति अस्ति. प्रशान्त् महोदय, भवान् पठति वा? छन्द परंपरा छंदो ज्ञानमिदं भवात् भगवतो लेभे सुराणां गुरुः तस्मात् दुश्चयवनस्ततो सुरगुरुर्माण्डव्यनामा ततः माडव्यादपि सैतवस्तत ऋषिर्यास्कतस्ततः पिङ्गलः तस्येदं यशसा गुरोर्भुवि धृतं प्राप्यास्मदाद्य क्रमात्. पिङ्गलः छन्दो विचिति छन्दसूत्रम्. एषः एतत् पद्यं तत्र छन्दो विचितिः तत्र दृश्यते. पिङ्गळाचार्यः लिखितवान्, रचितवान्. अत्र छन्दः. क्षम्यतां महोदय, सङ्गाणदोषः द्वितीय पद्ये माण्डव्यादपि नकारः is missing. Nakara is missing. Mandavya. Oh, yeah. धन्यवादः महोदय. अनन्तरम् अहम् अस्तु, धन्यवादः. अनन्तरम् अहं परिष्करोमि. So छन्दो ज्ञानमिदं. So छन्दस्य ज्ञानं कस्मात् कः प्राप्तवान् इति अस्ति, परम्परा अस्ति. भवात् भगवतो, भगवतो इत्युक्ते शिवः, लेभे तस्मात् प्राप्तवान्, कः प्राप्तवान्? सुराणां गुरुः. सुरः इत्युक्ते देवः, देवानां गुरुः यः कः? बृहस्पतिः. अतः भगवतो तस्मात् शिवात् बृहस्पतिः प्राप्तवान्.
अथ सुराणां गुरुः इत्युक्ते बृहस्पतिः तस्माद् दुष्यवणः प्राप्तवान् बृहस्पतेः दुष्यवणः प्राप्तवान् ततः असुरगुरुः अपि प्राप्तवान् शुक्राचार्यः असुरगुरुः सः अपि प्राप्तवान् तदनन्तरं माण्डव्यनामा ततः माण्डव्यः अपि प्राप्तवान् शुक्राचार्यात् माण्डव्यः अपि प्राप्तवान् तदनन्तरं माण्डव्यादपि सैतवस्तत इत्युक्ते सैतवः प्राप्तवान् माण्डव्यात् सैतवः प्राप्तवान् ऋषिर्यास्कस्ततः यास्कः इति ऋषिः अस्ति तस्मात् सैतवात् यास्कः प्राप्तवान् तदनन्तरं पिङ्गळः अपि प्राप्तवान् यास्कात् पिङ्गळः अपि प्राप्तवान् इति छन्दपरम्परा शिवः आरभ्य पिङ्गळपर्यन्तं लिनियेज् तदेव श्लोकरूपेण तत्र पद्यरूपेण तत्र अस्ति पद्यं न श्लोकमेव वदामि श्लोकरूपेण तत्र अस्ति तदेकं यशसा गुरुर्भुवि धृतं प्राप्यास्मदाद्यः क्रमात् एतादृशं क्रमेण प्राप्तवान् शिवात् बृहस्पति अनन्तरं दुष्ट्यवनः इट्स् रियलि हार्ड् दुष्ट्यवनः शुक्राचार्यः माण्डव्यः सैतवः यास्कः अनन्तरं पिङ्गळः अस्तु तत्र छन्दशास्त्रस्य अस्तु असुरगुरु शुक्राचार्यः असुरगुरुः शुक्राचार्यः छन्दशास्त्रस्य आद्यः प्रवर्तकः भगवान् पिङ्गळाचार्यः एव छन्दशास्त्रं लिखितवान् आद्यः इत्युक्ते द फस्ट् author प्रवर्तकः इत्युक्ते author the first author आद्यकविः इति वदामः किल वाल्मीकिः आद्यकविः आदिकविः तादृशम् आद्यप्रवर्तकः इत्युक्ते पिङ्गळाचार्यः अस्तु अत्र छन्दः वैदिकः छन्दः इत्यपि अस्ति लौकिकः छन्दः इत्यपि अस्ति अत्र भेदः कः इत्युक्ते पादः तत्र पादः इत्युक्ते one verse so पादः इत्युक्ते अत्र वयं पद्ये पश्यामः चेत् 4 पादाः भवन्ति 1 quarter so 4 quarters makes one padyam so 1 quarter इत्युक्ते पादः वयं समयः अपि वदामः किल अत्र 1:15 इत्युक्ते सपाद एकवादने इति वदामः किल so पादः इत्युक्ते क्वार्टर् so 1 part 4 parts in a padyam पद्ये 4 पादाः भवन्ति एकः पादः इत्युक्ते क्वार्टर् इति अर्थः out of 4 parts 1 part तत्र पादस्य विषये वैदिक छन्दसि किमपि निरोधः नास्ति इत्युक्ते तत्र any number of padas can be there is no restriction निरोधः नास्ति इत्युक्ते किमपि प्रिवेन्शन् तत्र किमपि नास्ति अतः पादः 4 अपि भवन्ति नो चेत् 7 पादाः अपि भवन्ति 8 पादाः अपि भवन्ति वेदेषु किन्तु लौकिकछन्दः वृत्तम् इत्यपि उच्यन्ते तत्र केवलं 4 पादाः एव भवन्ति it's like rigid fixed you can't have more than 4 padas अक्षराणि विषये अपि
छन्दसि किञ्चित् किं वदामि, तत्र किमपि एतादृशमेव केवलम् 8 अक्षराणि एव भवितव्यम्, 11 अक्षराणि एव भवितव्यं प्रत्यस्मिन् पादे इति कोऽपि निरोधः तत्र नास्ति. तत्र it is little flexible. The Vedas, the chandas in Vedas are little flexible. एकम् अक्षरम् अधिकमपि भवति, एकम् अक्षरं न्यूनमपि भवति. एकम् अक्षरम् अधिकं भवति चेत् भूरिक् इति वदन्ति, एकम् अक्षरं न्यूनं भवति चेत् निच्छ्रुत् इति वदन्ति. अक्षरद्वयम् अधिकं भवति चेत् पादे, एकस्मिन् पादे अक्षरद्वयम् अधिकं भवति चेत् स्वराट् इति उच्यन्ते. अक्षरद्वयं न्यूनं भवति चेत् विराट् इति उच्यन्ते. अतः वेदेषु तत्र किमपि निरोधः नास्ति अक्षराणां विषये. किन्तु लौकिकछन्दसि तत्र संख्या अस्ति. एकस्मिन् पादे केवलं 8 अक्षराणि एव भवितव्यम्, 11 नो चेत् 12 अक्षराणि एव भवितव्यम् इति सन्ति तत्र. अतः तत्र वैदिकछन्दस् it is little flexible. There is no particular restriction with regard to the number of letters in a pada, in a verse. And Lagu Guru Prastarah, the arrangement of Lagu Guru. Idanim chinta mastu Lagu Guru ityukte kim iti vishe chinta mastu. Lagu ityukte ekamatra bhavati. A ityukte Lagu. Guru ityukte मात्रद्वयं भवति. अतः लघु इत्युक्ते अ, गुरु इत्युक्ते आ, तादृशम् इ. ह्रस्ववर्णः सर्वे अपि लघुः, दीर्घवर्णाः सर्वे अपि गुरुः. तत्र वैदिकछन्दसि तत्र लघु गुरु इति तत्र अस्ति, किन्तु तत्र अरेञ्ज्मेण्ट् नास्ति, तत्र पैटर्न् नास्ति. कुत्र गुरु अक्षरं भवितव्यं, कुत्र लघु अक्षरं भवितव्यं, तादृशं तत्र किमपि नियमः नास्ति. किन्तु लौकिकछन्दसि तत्र अस्ति. तत्र लघुवर्णः अस्ति चेत् उदाहरणार्थं तत्र इन्द्रवज्र नो चेत् उपेन्द्रवज्र, ये सर्वे अपि लौकिकछन्दांसि. सो तत्र किं भवति इत्युक्ते तत्र अस्ति द्वितीयः वर्णः एव लघु भवितव्यं, तृतीयवर्णः नो चेत् षष्ठः वर्णः, तादृशं तत्र अस्ति. There is a restriction there. Only the second letter can be a laghu, or can be a 7th letter can be a laghu. There is some rule is there, fixed rule is there. यदा वयं पठिष्यामः अवगच्छन्ति, चिन्ता मास्तु. So the main thing here is the arrangement of Laghu Guru can be anything here in Vedas. Ityukte, there is no specific pattern there. Whereas in Laukika Chandas, we have a pattern. So it is, Laukika Chandas is more complicated when compared to Veda Chandas. And Gayatri, Anushtup, Jagati, ye sarve api Vaidika छन्द उदाहरणानि. इन्द्रवज्र उपजाति लौकिक छन्दसेः उदाहरणानि. अत्र प्रयोगः इति वयं पश्यामः चेत् वेदेषु एव दृश्यते. अतः एव वैदिकः छन्दः इति उच्यन्ते. किन्तु वेदं विहाय अन्ये सर्वे अपि लौकिक छन्दः एव. इत्युक्ते तत्र काव्येषु दृश्यते लौकिकछन्दः, महाभारते, रामायणे, भगवद्गीते, येषु सर्वेषु दृश्यते लौकिकछन्दः. अत्र एकम् उदाहरणं पश्यामः तत्र वैदिकछन्दस्य विषये. वयं सर्वे जानीमः गायत्री मन्त्रं. तत्र प्रथमः
Om Bhur it is called Vyahriti. So those are special words which are added to some mantras before the beginning of a mantra to give positive vibration. So it doesn't become part of a mantra. So mantra is starting from only Tatsavitur Varenyam. So Pratamaha Padaha Tatsavitur Varenyam. Tatra Sapta Aksharani Santi. Ta Sa Vi Tu Rva Re Nyam. Tatra Sapta Aksharani Santi. Tatra Dvitiya Ashta Aksharani Santi. Ba iti ekam aksharam. Rgo ekam aksharam. De Va iti ekam aksharam. De iti ekam aksharam. Sya iti ekam aksharam. Tadrisham vayam pashyamah chet tatra ashta aksharani santi dvitiyapade api tritiyapade api. अतः वयं पूर्वं दृष्टवन्तः यदा एकम् अक्षरं न्यूनं भवति नित्सित् इति उच्यन्ते. अत्र प्रथमपादे तादृशमेव अस्ति. अत्र 7 अक्षराणि एव सन्ति, एकम् अक्षरं न्यूनम् अस्ति. अत्र गायत्री इति छन्दः, गायत्री छन्दः छन्देः नाम गायत्री इति कारणेनैव एतस्य मन्त्रस्य नाम अपि गायत्री. तत्र देवता सूर्यदेवता एव अस्ति. सवितुर् इत्युक्ते सविता देवता, सूर्यदेवता एव अस्ति. किन्तु एतस्य मन्त्रस्य छन्देः नाम गायत्री. गायत्री छन्दे सामान्यतया प्रत्येकस्मिन् पादे 8 अक्षराणि भवन्ति. किन्तु तत्र प्रथमपादे केवलं 7 अक्षराणि एव सन्ति. द्वितीय तृतीयपादे एव 8 अक्षराणि सन्ति. अतः एतस्य नाम नित्सृत् गायत्री इत्यपि उच्यन्ते. अत्र 1 letter is less in the first pada. So नित्सृत्, नित्सृत् इत्युक्ते 1 letter less इति अर्थः. प्रथमपादे तादृशमेव अस्ति. अतः नित्सृत् गायत्री इत्यपि उच्यन्ते. किमपि संशयः अस्ति वा? अतः the chanda which you see in Vedas are lot more easier because there is no pattern for the Lagu Guru letters. That is the main difference between the Veda chandas in Veda and the chandas in the literatures like in Mahabharata and Ramayana. Because the Lagu Guru pattern is only in Laukika chandas. It is not there in Vaidika chandas. So that is the main difference. So because of this Lagu Guru pattern and also with respect to the number of syllables in each pada, there is no restriction with respect to Vedas. It's not like very strict rule is applied there. There can be 1 letter more in a pada, there can be 1 letter less in a pada, there can be 2 letters more in a pada, there can be 2 letters less in a pada, but like that we can't do in Laukika chandas. In Laukika chandas, there is specific rules are there for different chandas are there in Laukika. For each chandas, some rule is there where they have specified only these many letters are allowed in each pada. So pratyekasmin pade kati aksharani bhavitavyam iti niyamah asti chandashastre. Tatra guru kutra bhavati ekasmin pade lagu kutra bhavati tadapi asti. Atah eva tatra vrittam ityukte meter iti artah. So that arrangement of lagu guru aksharani is there in Laukika chandas. So that's why it's a little more complicated when compared to the chandas in Vedas. गायत्री मंत्रस्य sorry गायत्री मंत्रस्य चतुर्थपादे नव धियो यो न प्रचोदयात् 9 letters are there. No, 8.
8 letters, yeah. अस्तु किमपि संशयः अस्ति वा? न महोदय। अस्तु भगवद्गीता 10th अध्याये भगवान् कृष्णः अवदत् गायत्री छन्दसा महम्, means amongst the chandas Gayatri is the best. I am the Gayatri chanda. अग्रिम स्लैड् मध्ये आगच्छति तदपि भगवान् कृष्ण इस् छन्दस्, गायत्री he is the अनुष्टुप् छन्दसि तत्र अष्ट अक्षराणि सन्ति निर्दिष्टं अस्ति खलु भगिनि तत्र? अस्ति। तर्हि तद् वैदिकछन्दस् मध्ये कथम् आगच्छति? लौकिकछन्दस् मध्ये सङ्ख्यागणनां तत्तु see even in Gayatri mantra there is a difference in the Laukika Chandas and Vaidika Chandas. In Vaidika Chandas pratyekasmin pade ashta aksharani bhavanti Gayatri. Kintu in Laukika Chandas pratyekasmin pade षड aksharani eva bhavanti. Only 6 letters in each pada. Okay. So in the end count it should be 24 syllables. But how that syllables is getting divided, it is different in Veda Gayatri and in Laukika Gayatri. This Halanta Varna, Halanta Varnam is not considered as a full letter. No, it needs the help of Swara. Okay. So this Gayatri Anushtup Jagati etat sarvam Laukika Chandasa api bhavati. Kintu tata niyamaha kinchit dinaha bhavati. So, like I said, in Gayatri itself it should be normally 8 ashta aksharani bhavanti pratyekasmin pade. Kintu tatra nyunam asti pratama pade. Ekam aksharam nyunam asti. Tadrisham atra anushtup iti asti chet tatra एकम अक्षरम अधिकमपि भवति नो चेत् एकम अक्षरम न्यूनमपि भवति तादृशं वयं लौकिक छन्दसि न कर्तुं शक्नुमः. Even anushtup will be there in laukika chandas also, but anushtup ityukte it has to be there 8 letters in each pada, right? So you'll be having 32 syllables in laukika chandas. It will be for sure 32 syllables will be there. Okay. So all these chandas which are in, because these are primary chandas. So agrima slide pashyamaha. Tatra chandasu, these 7 chandas are very important chandas. In Vedas, these are the very commonly used chandas. So, kopi patati va? Yeah. Chandasu kati aksharani santi. Chandas Gayatri 24, Ushnik 28, Anushtup 32, Bruhati 36, Panktihi 40, Trishtup 44, Jagati 48. Prathamam Chandas Tripada Gayatri Sarvanukramani Gayatri Chandasam Mata Gayatri Chandasa Maham Bhagavad Gita 10.35. Atra pashyantu tatra sapta chandamsi santi. Ye sarve vedeshu mukhya chandaha mukhya chandamsi. And tatra Gayatri chandasa mata. Ityukte Gayatri is the first considered as the first chandas. From there only the rest of the chandas are getting originated. Iti artha. So Gayatri eva chandasa mata. Pratamam chandas tripada Gayatri. So Gayatri is the first one. Atra pashyantu, so in each
chandas you see it increases by 4 aksharas, 4 syllables. 24, 28, 32, 36, 40, 44, 48. So the Gayatri is the first one. From there only, slowly the rest of the chandas syllables are getting added. So that's so. For example, here in Ushnik, if you see, this 24 syllables come there, but before that 24 syllable, 4 syllables are added. And that 4 syllable will be something like praising the God or describing the God. Then the mantra starts. So like that only in Anushtup also. So in Anushtup, the Gayatri Chandas will be there, but we are adding one more pada there. Extra one more pada. In Gayatri we have only 3 padas. So in 3 padas we have in each pada 8 letters, 8 aksharani. Whereas in Anushtup we have 4 padas. So in each pada, one pada itself is getting added here in Anushtup. So like Gayatri, it has 3 padas first, then one more pada is added there in Anushtup. So like that only. So all these chandas gets originated only from Gayatri. Gayatri eva mata. So Gayatri chandasamaham. Krishna eva vadati. Bhagavad Gitayam Gayatri chandas ahameva iti vadati. Chandaha Gayatri chandaha ahameva iti. So Gayatri is the important chandas, the first chandas from which the rest of them have come. And sapta chandamsi santi. Sapta chandamsi api suryasya sapta ashvaha iti uchyante. So it is treated as the 7 horses of the sun god, the 7 chandas. Chandasya upayogah. So chandah ityukte tasya upayogah kah. Idanim chandah ityukte kim iti vayam drishtavantah. Smaranartham. So if there is some big shloka, for example, for vibhakti, remembering the vibhakti of Rama Shabda in Ekavachana form, there is a shloka. Ramo Rajamani Sada Vijayate Ramam Ramesham Bhaje. So if you know that shloka, you can know the Ekavachana form of the Rama Shabda in all the vibhaktis. All the 7 vibhakti, yeah. All the 7 vibhaktis, not only 7, Sambodhana also comes there. Sambodhana. Sambodhana also comes. So all the 8 you can know if you know that shloka. Bho Rama, Bho Rama. Bho Rama Mamuddara. Then apamrityum varayitum ma chadayatiti chandah. Ityukte apamrityum ityukte untimely death. Eka katha asti. Atra Adiseshah bhumim vahati. Saha भूम्याः भारम् अस्ति इति कारणेन सः चिन्तयति भूम्यां किम् अस्ति इति सः चिन्तयति. अतः किं करोति, एकवारं भूमिम् आगच्छति. तत्र आगत्य सः पर्वताः पश्यन्ति, वृक्षाः पश्यन्ति, वनानि पश्यन्ति, नदीः पश्यन्ति. सः आनन्देन सर्वं पश्यति. तस्मिन् समये तत्र गरुडः आगच्छति. आदिशेषस्य शत्रुः गरुडः तं मारयितुम् इच्छति. अतः पार्श्वे आगच्छति, आदिशेषस्य पार्श्वे आगच्छति. तस्मिन् समये आदिशेषः वदति, अहं छन्दशास्त्रस्य गुरुः, अतः कृपया छन्दशास्त्रं शृणोतु, अहं पाठयामि, भवान् अपि जानन्तु छन्दशास्त्रम् इति. सः बहवः छन्दांसि सः पाठयति. तस्मिन् समये गरुडः अपि आनन्देन शृणोति.
यदा सः किञ्चित् मग्नः अभवत् तस्मिन् समये आदिशेषः चिन्तयति गरुडः इदानीम् आनन्देन शृणोति, एतस्मिन् समये अहं पलायनं करोमि इति सः चिन्तयति। अतः आदिशेषः एतत् पद्यं वदति। हरेर्नाम सौख्यं हरेर्नाम मुख्यं हरेर्नाम जय्यं हरेर्नाम जप्यं हरेर्नाम चित्वा हरेर्नाम गीत्वा भुजङ्गप्रयातं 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 भुजङ्गप्रयातम् इति भुजङ्गप्रयातम् इत्यपि एकः छन्देः नाम। सो तत् छन्दमपि सः पाठयति। तस्मिन् समये उत्तमं श्लोकम् उत्तमं श्लोकं very for to listen to. Shravana Sukham. Very poetic. Bhavati api samyak gayati. धन्यवादः महोदय। अतः एतादृशं सः गायति। मन्दं मन्दं समुद्रं प्रति गच्छति। समुद्रस्य अन्तः गन्तुं समये एव गरुडः अवगच्छति, आदिशेषः पलायनं करोति, अहं गृह्णामि इति पार्श्वे आगच्छति। किन्तु आदिशेषः समुद्रस्य अन्तः गच्छति। गरुडः कोपेन वदति, भवान् मां वञ्चितवान् इति कोपेन वदति। किन्तु आदिशेषः वदति, अहं न वञ्चितवान्, अहम् उक्तवान् भुजङ्गप्रयातम् इति एकवारं न 4 वारम् अहम् उक्तवान्, किन्तु भवान् एव न अवधेयं दत्तवान्, न श्रुतवान्। अत्र भुजङ्ग इत्युक्ते सर्पः इति अर्थः, प्रयातम् इत्युक्ते गतं, सर्पः गतम् इति अर्थः। अतः अहम् उक्तवान् किन्तु भवान् एव न श्रुतवान् इति आदिशेषः वदति। गरुडः अपि अवगतवान् किम् अभवत् इति, किन्तु सः छन्दशास्त्रं ज्ञातवान्, आनन्देन छन्दशास्त्रं श्रुतवान्। अतः गरुडः अपि किमपि न कृतवान्, अस्तु अहं छन्दशास्त्रम् इदानीं जानामि। अतः सः न मारितवान् आदिशेषम्। अतः अत्र अपमृत्युं वारयितुं माच्छादयतीति छन्दः। सो सर्पस्य मरणं न अभवत्, so the untimely death of sarpah didn't happen. So it is believed that if we say the padyam or the chandas in a proper manner, if we recite it properly, then the untimely death can be avoided. So bhujanga prayatam ityapi ekasya chandehe नाम। वयम् अनन्तरं तस्मिन् विषये पठिष्यामः। एतस्मिन् छन्दसि तत्र 12 अक्षराणि भवन्ति प्रत्येकस्मिन् पादे। प्रथमपादे अपि 12, तादृशं द्वितीय तृतीय चतुर्थे सर्वेषु पादेषु 12 अक्षराणि भवन्ति। भवानी अष्टकमपि भुजङ्गप्रयातं, तस्य छन्दः अपि भुजङ्गप्रयातमेव। अस्तु। Adishankara Bhagavad-pada has done several shlokas in Bhujanga Prayata Chandas. Sharada Bhujanga Stotram, Subramanya Bhujanga Stotram iti. सत्यं सत्यं, तदपि भुजङ्गप्रयातम्, अतः एव भुजङ्ग इति नामः अपि तत्र अस्ति। सम्यक्, धन्यवादः महोदय।
Samyata, kids are leaving to school. अस्तु, तत्र पारिभाषिकपदानि इत्युक्ते टेक्निकल टर्म्स्. सो टेक्निकल टर्म्स् इत्युक्ते पारिभाषिकपदानि. अत्र कानिचनानि पदानि सन्ति छन्देः विषये. पद्यं, पादः, अक्षरं, लघुः, गुरुः, यतिः. पद्यम् इत्युक्ते पद्ये 4 पादाः भवन्ति. So 4 verses are there in a padyam. पादः इत्युक्ते तत्र श्लोकः एकं श्लोकम् अस्ति. शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये इति अस्ति. तत्र प्रथमः पादः शुक्लाम्बरधरं विष्णुं. शशिवर्णं चतुर्भुजम् इति अपि एकः पादः. प्रसन्नवदनं ध्यायेत् इत्यपि एकः पादः. सर्वविघ्नोपशान्तये इत्यपि एकः पादः. तत्र 4 पादाः सन्ति. 4 पादाः अपि सन्ति इति कारणेन पद्यम् इति उच्यन्ते. पादः इत्युक्ते एकः भागः. अत्र 4 भागाः सन्ति एतस्मिन् पद्ये. एकः भागः पादः इति उच्यन्ते. अक्षरम् इत्युक्ते व्यञ्जनं योगः स्वरः भवति, नो चेत् केवलं स्वरः अपि एकम् अक्षरम् इति उच्यन्ते. अत्र पश्यतु, शुक्लाम्बरधरं विष्णुम् इति अस्ति. तत्र प्रथमपादे 8 अक्षराणि सन्ति. अत्र शु इति एकम् अक्षरम्. अत्र पश्यतु, व्यञ्जनं योगः स्वरः. सो व्यञ्जनं शकारः अस्ति, उकारः स्वरः अस्ति, अतः शु इति एकम् अक्षरं भवति. क्ला इत्यपि अस्ति, तत्रापि तादृशमेव. अत्र व्यञ्जनम् अस्ति, ककारः, लकारः, तदनन्तरं स्वरः आकारः अपि अस्ति, अतः एतदपि एकम् अक्षरं भवति. अत्र अक्षरं वयं कथं पृथक् कुर्मः चेत्, सामान्यतया अक्षरम् इत्युक्ते वर्णः. तादृशं व्याकरणशास्त्रे अक्षरम् इत्युक्ते वर्णः, एकः वर्णः. 1 letter is 1 अक्षरम्. किन्तु छन्दशास्त्रे अक्षरम् इत्युक्ते 1 syllable. It's not 1 letter, it is 1 syllable. So शु इत्यपि एकम् अक्षरं, क्ला इत्यपि एकम् अक्षरं. These are all syllables. So अत्र स्वरः यत्र यत्र दृश्यते तत्र पृथक् कुर्वन्तु. So after each swara, you have to break. So you have to break after each swara ityukte tatra ukarah asti, tadanantaram break. Tadanantaram la, kla iti asti, akarah asti ante, tadanantaram one pritak kurvantu. Ba tatra akarah asti ante, atah tatra api ra, dha, ram. अत्र रम् इति अन्ते भवति, अतः अनुस्वारः अस्ति चेत् तदपि स्वीकुर्वन्तु. अत्र रा केवलं रा न, अनुस्वारः सर्वदा स्वरस्य सह एव भवति, अतः स्वरस्य स्वरेण सह एव भवति, अतः तत्र रम् इति भवति. So you can't split it like ra, then anuswara pritak na kartum shaknumah. Anuswara will be always associated with a swara letter only. So you have to add it to the ante akarah asti. So swara, add that also to it. So ram. Vi tatrapi swarah asti ante ikarah asti. Tadanantram vishnum. Tatrapi tadrishameva. Anuswarah, we can't break it separately. It always comes with the swara. Before that ukarah asti. Atah vishnum.
नुम् श्नुम् इति भवति। अतः किमपि श्लोकं किमपि पद्यं स्वीकुर्वन्तु, प्रत्येकस्मिन् पादे स्वरात् अनन्तरं पृथक् कुर्वन्तु. You should need a break after a swara. You should do a breaking thing after a swara. Okay. शशिवर्णं चतुर्भुजमपि तादृशमेव यत्र स्वरः अस्ति अन्ते पश्यतु. अत्र शकारः, अन्ते अकारः अस्ति. शी तत्र इकारः अस्ति. व तत्र अकारः अस्ति. ऋणं तत्रापि अनुस्वारः अस्ति. अतः with the anuswara it gets the break, and like you have to break, you have to divide the letters based on the swara, and if anuswara is there, that also you should take into account. Cha tatrapi ante swarah eva asti. Ichi yogah tu api tadrishameva. Atah swarah anantaram you have to give a break, split it like that. Okay. Ante jam tatrapi tadrishameva. Atra anuswarah tatra makarah asti. Because it is in the end of the pada, makarah eva bhavati. So tadapi ekam aksharam bhavati. So like this only the split happens. So aksharam ityukte etadrishameva bhavati. अनन्तरं लघु गुरु विषये पश्यामः. किमपि संशयः अस्ति वा? Because breaking of the letters into like syllables is you need to be very careful. If you have any doubt, please ask. किमपि संशयः अस्ति वा? Clear? No. Okay. So look for the swara letter there. Okay. Because only when we add a swara, because the vyanjanam, only vyanjanam we can't break. Vyanjanam will be always associated with a swara only. Next is laguhu guruhu. Lagu guru ityukte kim? Tra lagu aksharani api bhavanti, guru aksharani api bhavanti. लघु इत्युक्ते ह्रस्वस्वराः. ह्रस्वस्वराः सर्वे अपि लघु. तादृशं तत्र व्यञ्जनं योगः ह्रस्वस्वरः अपि लघु एव. सो क नो चेत् छि फु धृ ये सर्वे अपि लघु. तादृशं गुरु इत्युक्ते दीर्घस्वराः. दीर्घस्वराः व्यञ्जनं योगः दीर्घस्वराः तदपि गुरुः एव. अत्र महाकाय तत्र मा अत्र वयं पृथक् कुर्मः चेत् मा इति एकम् अक्षरं, हा इति एकम् अक्षरं, का इत्यपि एकम् अक्षरं, य इत्यपि एकम् अक्षरं. तत्र मा लघु. किमर्थं? तत्र लघु स्वरः ह्रस्वस्वरः अस्ति, मकारः अस्ति, अतः लघु. हा दीर्घः, का अपि दीर्घः, अतः गुरुः. यकारः ह्रस्वः, अतः लघुः. अतः अक्षराणि एतादृशं पृथक् कुर्वन्तु. तदनन्तरं गुरु लघु. किन्तु गुरुविषये अन्यः नियमाः अपि सन्ति. तत्र ह्रस्वस्वरः अस्ति चेदपि ते गुरुः भवति. कथं? तत्र अनुस्वारः नो चेत् विसर्गः ह्रस्वस्वरात् अनन्तरम् अनुस्वारः नो चेत् विसर्गः अस्ति चेत् तदपि गुरुः भवति. अतः अम् इति अक्षरं गुरुः. इट्स् नाट् ए लघु अक्षरम्. अकारः ह्रस्ववर्णः एव, किन्तु तत्र अनुस्वारः अस्ति. अतः गुरुः. एतत् अक्षरं गुरुः. कः? तत्रापि तादृशमेव. तत्र विसर्गः अस्ति, अतः
एषः अपि गुरुः रुः विसर्गः अस्ति अतः गुरुः भम् तत्र अनुस्वारः अस्ति अतः लघु अत्र ह्रस्वस्वरः योगः संयोगः किमपि संयुक्तवर्णः अस्ति चेदपि ह्रस्वस्वरात् अनन्तरं तदपि गुरुः भवति अत्र विष्णुः इति अस्ति तत्र शकारः अस्ति तदनन्तरं नकारः अस्ति अतः ह्रस्वस्वरः कुत्र अस्ति वि अत्र इकारः अस्ति वकारः योगः इ अत्र ह्रस्वस्वरः अस्ति ह्रस्वस्वरात् अनन्तरं संयोगवर्णः अस्ति शकारः णकारः अतः वि गुरुः भवति अतः यदा तत्र किमपि ह्रस्ववर्णः अस्ति चेत् तस्मात् अनन्तरं किम् अस्ति इति पश्यन्तु तस्मात् अनन्तरम् अनुस्वारः अस्ति वा विसर्गः अस्ति वा नो चेत् किमपि संयुक्तवर्णः अस्ति वा इति पश्यन्तु अस्ति चेत् गुरुः एव अतः तत्र वि लघुवर्णः नास्ति तस्मात् अनन्तरं संयुक्तवर्णः अस्ति अतः वि गुरु अक्षरम् श्नुः अपि गुरु अक्षरं तत्र विसर्गः अस्ति अतः गुरु अक्षरम् भिक्षा तत्रापि बि अत्र इकारः अस्ति किन्तु तस्मात् अनन्तरं ककारः अस्ति शकारः अस्तिक्षा इत्युक्ते ककारः शकारः आकारः ककारः शकारः संयुक्तवर्णः अतः बि इत्यपि गुरुः एवक्षा गुरुः आकारान्तः अस्ति अन्ते अतः तदपि गुरुः एव अतः शुक्लाम्बरधरं विष्णुं तत्र शु गुरुः वा लघुः वा लघु वा गुरु गुरु किमर्थं गुरु अनन्तरं संयुक्तवर्णम् अस्ति क्ला सत्यं गुरु लघु क्ला गुरु आकार अस्ति दीर्घ लघु संयुक्त लघु न अत्र स्वरात् अनन्तरमेव द्रष्टव्यं किल अत्र शु तत्र उकारात् अनन्तरं संयुक्तवर्णः अस्ति अतः गुरुः अत्र अकारात् अनन्तरं संयुक्तवर्णः नास्ति रकारः एव रेपः एव अस्ति अतः लघु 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 ध अपि लघु रम् अपि लघु न तत्र किम् अस्ति गुरु अच्छा अनुस्वारः अस्ति अतः गुरु वि गुरु अनन्तरं युक्ताक्षरम् अस्ति सम्यक् श्नुम् अपि गुरु एव तत्र अनुस्वार अस्ति अतः तत्र ह्रस्व अक्षरम् अस्ति चेत् झटिति पश्यतु अनन्तरं किम् अस्ति अत्र उपरि अनुस्वारः अस्ति वा नो चेत् विसर्गः अस्ति वा नो चेत् संयुक्ताक्षरम् अस्ति वा इति पश्यन्तु चतुर्भुजं लघु लघु शी लघु व गुरु अनन्तरं ऋणम् अस्ति ऋणं गुरु अनुस्वार अस्ति च लघु तु गुरु अनन्तरं
सत्यं ऋभु सम्यक् लघु च लघु गुरु किमर्थं लघु अत्र मकारः अस्ति किल मकारः अस्ति चेत् तत्र अनुस्वारः अन्ते पादस्य अन्ते भवति इति कारणेन तत्र मकारः प्र लघु स गुरु अकौंट नंबर कोड किं महोदय No, not for you, Bhagini. Kshamata. न अपि लघु व लघु द अनन्तरम् अनुस्वार अस्ति न अनुस्वारः राइट सो लघु नम इज गुरु बिकॉज ऑफ टू रीजन्स अनुस्वार अस्ति अनन्तरं संयुक्त अक्षर अस्ति but ध्या गुरु only one ध्या गुरु यत् गुरु दीर्घ सर्वविघ्नो प्रशान्तये स गुरु रब्ब अनन्तरं सर्व लघु गुरु sorry लघु लघु वि गुरु घ्नो अस्ति घ्नो इज गुरु ओकार प इज लघु शा गुरु त लघु ये गुरु लघु एकार एकार इज गुरु गुरु लघु नास्ति गुरु एव गुरु क्षम्यताम् अस्तु इदानीं स्थगयामः अग्रिमवर्गे वयं पठिष्यामः अन्याः विषयाः प्रार्थनाश्लोकं कोऽपि वदति वा अहं वदामि महोदय सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ओम श्री गुरुभ्यो नमः हरिः ओम धन्यवाद शुभरात्रि शुभदिनं भवति शुभदिनं भवतु धन्यवादः महोदय भगिनी इतोपि कति कक्षाः भविष्यन्ति